श्री गणेशाय नमः। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामि तम्। यन्नामस्मरणादैन्यं पापं तापश्च नश्यति भीतिग्रहार्तिदुःस्वप्नं दत्तात्रेयं नमामि तम्। दद्रुस्फोटककुष्ठादि महामारी विषूचिका नश्यन्त्यन्येऽपि रोगाश्च दत्तात्रेयं नमामि तम्। संगजादेशकालोत्था अपि सांक्रमिका गदा शाम्यन्ति यत्स्मरणतो दत्तात्रेयं नमामि तम्। सर्पवृश्चिकदष्टानां विषार्तानां शरीरिणां यन्नाम शान्तिदं शीघ्रं दत्तात्रेयं नमामि तम्। त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नाम क्रूरभीतिघ्नं दत्तात्रेयं नमामि तम्। वैर्यादिकृतमन्त्रादिप्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामि तम्। यच्छिष्यस्मरणात् सद्यो गतनष्टादिलभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामि तम्। जयलाभयशः काम दातुर्दत्तस्य यस्तवं भोगमोक्षप्रदस्येमं पठे दत्तप्रियो भवेत्। इति श्रीमद् परमपूज्य श्री वासुदेवानंद सरस्वती विरचित दत्तस्तवस्तोत्रं संपूर्णम्। श्री गुरुदेव दत्त।